त्रिषष्टितमः सर्गः। एतैरन्यैश्च बहुभिर्वाक्यैर्वाक्य विशारदः मां प्रशस्याभ्यनुज्ञाप्य प्रविष्ट स स्वमालयं कन्दरात्तु विसर्पित्वा पर्वतस्य शनैः शनैः अहं विन्ध्यं समारुह्य भवत प्रतिपालये। अद्यत्वेतस्य कालस्य वर्षं साग्रशतं गतं देशकालप्रतीक्षोऽस्मि हृदि कृत्वा मुनेर्वचः महाप्रस्थानमासाद्य स्वर्गते तो निशाकरे मां निर्दहते संतापो वितर्कैर्बहुभिर्वृतम् उदितां मरणे बुद्धिं मुनिवाक्यैर्निवर्तये बुद्धिर्यातेन मे दत्ता प्राणानां रक्षणे मम सा मे पनयते दुःखं दीप्ते वाग्नेशिखातमः बोध्या बोध्यता च मया वीर्यं रावणस्य दुरात्मनः पुत्रः सन्तर्जितो वाग्भिर्नत्राता मैथिली कथं तस्या विलपितं श्रुत्वा तौ च सीता वियोजितौ न मे दशरथस्नेहात् पुत्रेणोत्पादितं प्रियं तस्य त्वेवं ब्रुवाणस्य संहतैर्वानरैः सह उत्पेतस्तुस्तदा पक्षौ समक्षं वनचारिणां सदृष्ट्वा स्वां तनुं पक्षैरुद्गतैररुणच्छदैः प्रहर्षमतुलं लेभे वानरांश्चेदमब्रवीत् निशाकरस्य राजर्षेः प्रसादादमितौजसः आदित्यरश्मिनिर्दग्धौ पक्षौ पुनरुपस्थितौ यौवने वर्तमानस्य ममासेद्यः पराक्रमः तमेवाद्यावगच्छामि बलं पौरुषमेव च सर्वदा क्रियतां यत्नः सीतामधिगमिष्यथ पक्षलाभो ममायम्बः सिद्धिप्रत्ययकारकः इत्युक्त्वा तान् हरीन् सर्वान् सम्पातिपतगोत्तमः उत्पपात गिरेशृङ्गा जिज्ञासु खगमो गतिं तस्य तद्वचनं श्रुत्वा प्रतिसंहृष्टमानसाः बभूवोर्हरेशार्दूला विक्रमाभ्युदयोन्मुखाः अथ पवनसमानविक्रमाः प्लवगवरा प्रतिलब्धपौरुषाः अभिजिदभिमुखां दिशं ययोर्जनकसुता परिमार्गणोन्मुखाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकियादिकाव्ये किष्किन्धाकाण्डे त्रिषष्टितमः सर्गः।